ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಚೈತ್ರ ಮಾಸದ ಕೃಷ್ಣ ಪಕ್ಷದ ಏಕಾದಶಿ ತಿಥಿಯಂದು ಅಂದರೆ ಇವತ್ತು ವರುಧಿನಿ ಏಕಾದಶಿಯನ್ನು ಆಚರಿಸಲಾಗುತ್ತದೆ ಈ ದಿನ ನಾವು ಶ್ರೀ ಪರಶುರಾಮ ದೇವರ ಒಂದು ಬಲು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ಪರಶುರಾಮ ಸ್ತುತಿ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಇಂದು ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ ಹಾಗೂ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ಆದಷ್ಟು ಹೆಚ್ಚು ಬಾರಿ ಕೇಳಿದರೆ ಜೀವನ ಪೂರ್ತಿ ಆಪತ್ತು ಸಂಕಷ್ಟ ಹಾಗೂ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಅಧಿಕ ಪುಣ್ಯ ಫಲ ದೊರೆಯುತ್ತದೆ ಮತ್ತು ದುಃಖಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಕ್ಷೇತ್ರ ಎಂದರೇನು ಎಂದು ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಈ ಶ್ಲೋಕದಲ್ಲಿ ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕವು ಹೀಗಿದೆ ಇಚ್ಛಾ ದ್ವೇಷ ಸಂಗಾತ ಶ್ವೇತನಾಧೃತಿ ಏತತ್ ಕ್ಷೇತ್ರ ಸಮಸಿಕಾರು ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಇಚ್ಛೆ ದ್ವೇಷ ಸುಖ ದುಃಖ ಸಂಗಾತವು ಚೇತನೆ ಧೃತಿ ಹೀಗೆ ಇಪ್ಪತ್ತ ಒಂದು ತತ್ವಗಳ ಸಮುದಾಯಕ್ಕೆ ಸವಿಕಾರವಾದ ಕ್ಷೇತ್ರವೆಂದು ಹೇಳಿದ್ದಾರೆ ಎಂದು ಭಕ್ತರೇ ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಕಾಪಾಡಿ ಪರಶುರಾಮ ದೇವರೇ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ದ್ವಾರೆ ಕಲ್ಪತರು ಗೃಹೇ ಸುರಗವೀಂ ಚಿಂತಾಮಣಿ ನಂಗದೆ ಪೀಯೂಷಂ ಸರಸೀಷು ವಿಪ್ರವದನೆ ವಿದ್ರೋ द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणि पीयूषम् सरसीषु विवप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणि पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदश द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदश द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीं चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुं ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणि नङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुं ग्रहे सुरगवीं चिन्तामणि नङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदश द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदश द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विवप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीं चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि नङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विवप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणि पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदश द्वारे कल्पतरुं ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदश द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीं चिन्तामणि नङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि पीयूषम् सरसीषु विपुप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गडे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गडे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गडे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गडे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणि पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याष्टतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् ग्रहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणिनङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुं ग्रहे सुरगवीं चिन्तामणिनङ्गदे पीयूषं सरसीषु विप्रवदने विद्याश्चतस्रोदशा द्वारे कल्पतरुम् गृहे सुरगवीम् चिन्तामणीरङ्गदे पीयूषम् सरसीषु विप्रवदने विद्याश्चतस्रोदशा